नमस्कार मित्राणि, शुभसन्ध्या। सम्प्रति वयं व्याकरणभागस्य कश्चन महत्त्वपूर्ण अंशः अस्ति स्त्रीप्रत्ययः। अतः वयं सम्प्रति स्त्रीप्रत्ययसन्दर्भे चर्चां कुर्मः। स्त्रीप्रत्यय अंशः प्रायः अष्टमश्रेणी, नवमश्रेणी, दशमश्रेणी पुनश्च द्वादशश्रेणी छात्राणां कृते अत्यन्त आवश्यकः भवति। कदाचित् अष्टमश्रेणी ये छात्राः सन्ति तेषां कृते तथा आवश्यकता न भवति, किन्तु तथापि पूर्वज्ञानाय किञ्चित् आवश्यकं भवति। पुनश्च ये काण्ट्राक्ट् टीचर् निमित्तमपि सिद्धतां कुर्वन्ति तेषां कृते अपि अत्यन्त महत्त्वपूर्ण अंशः अस्ति। अतः इदानीं वयं सर्वे विद्यालयतः आरभ्य शिक्षकपात्रतापरीक्षा निमित्तं ये अभ्यासं कुर्वन्ति, सिद्धतां कुर्वन्ति, वयं सर्वे सम्प्रति अत्र उपस्थिताः। तर्हि सम्प्रति प्रारम्भं कुर्मः। बहूनामपि निवेदनम् आसीत् कक्षा मध्ये उत्कलभाषायाः प्रयोगनिमित्तम्। अहं मध्ये मध्ये उत्कलभाषायाः अपि प्रयोगः अपि करोमि। तर्हि आरम्भं कुर्मः स्त्रीप्रत्ययसन्दर्भे। प्रारम्भिकसमये जानीमः स्त्रीप्रत्ययः इत्युक्ते का। स्त्रीप्रत्ययः अर्थात् स्त्रीलिङ्गः इति अपि वक्तुं शक्नुमः। पुल्लिङ्गस्य यः विपरीतः अस्ति तदेव भवति स्त्रीलिङ्गः। यथा बालकः स्त्रीलिङ्ग बालिका, एवं पुल्लिङ्गस्य विपरीतम् अस्ति यत् स्त्रीलिङ्गशब्दः तदेव अस्ति स्त्रीप्रत्ययः। प्रायतः स्त्रीप्रत्यये टाप् पुनश्च गीप् अर्थात् इ, टाप् अर्थात् आ, एतयोः एव प्रयोगः भवति। अग्रे पश्यामः। केचन स्त्रीप्रत्ययानाम् उदाहरणं पश्यामः। पुल्लिङ्गे कथम् अस्ति, तस्य स्त्रीलिङ्गरूपं कथम् अस्ति। नर्तकः पुल्लिङ्गे, नर्तकी स्त्रीलिङ्गे। अहं सरलसंस्कृतं व्यवहरामि, चिन्तयामि भवन्तः सर्वे अपि अवगच्छन्ति इति। तथैव नायकः नायिका, पितामहः पितामही। चित्रे अपि भवन्तः पश्यन्तु, नर्तकः एषः नर्तकः इति चिन्तयतु, एषा नर्तकी। तथैव पितामहः पितामही। अग्रे अस्ति चटकः चटका, कोकिलः कोकिला, अश्वः अश्वा। प्रथमवर्णः अस्ति पुल्लिङ्गः, अग्रिमः अस्ति स्त्रीलिङ्गः पदः। मूषिका, अयं मूषिकः वर्तते, एषा मूषिका। मूषिकः पुल्लिङ्गे, मूषिका स्त्रीलिङ्गे। तथैव भवत् भवन्ति, गच्छत् गच्छन्ति, बलवत् बलवन्ति, पठत् पठन्ति। प्रायः ये पात्रता परीक्षा निमित्तं सिद्धतां कुर्वन्ति ते तु उत्तराणि जानन्ति। अतः तेषां कृते अन्ते एव परीक्षा उपयोगिनः प्रश्नान् अहं स्थापितवान्। अतः पूर्णरूपेण वयं पश्यामः, अन्ते परीक्षा उपयोगिनः ये प्रश्नाः सन्ति तान् अपि पश्यामः। प्रायः परीक्षायां प्रश्नद्वयं भवितुम् अर्हति एव। अस्माकं स्त्रीप्रत्ययसन्दर्भे प्रायतः एतादृश केचन व्याकरणसूत्राणि सन्ति, यथा प्रथमे वयसि दिगोः, एवं प्रकारेण केचन व्याकरणनियमाः सन्ति। भवन्तः यदि व्याकरणनियमेन सह पठितुम् इच्छन्ति, उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा व्याकरणनियमेन सह पठितुम् अर्हन्ति। केचन शब्दाः सन्ति। अत्र एकं सूत्रं प्रारम्भिकसमये अस्ति। टिड्ड डाणञ्च द्र्योश्च दघञ्च मात्र च तयप् ठक् ठञ्च् कञ्च् क्वरप्। अर्थात् एतदेकं व्याकरणसूत्रम् अस्ति। सः अत्र वदति, यस्य प्रत्ययस्य अन्ते ट लोपो भवति तत्र प्रातिपादिके गिप् प्रत्ययः भवति। सरलेन वदामि, वनचरः वनेचरी, वनचरः वनेचरी। तथैव प्रथमे वयसि अर्थात् वयस अथवा यौवन अवस्थां यत्र दर्शयति तत्र गिप् प्रत्ययः भवति। यथा कुमार कुमारी, किशोरो किशोरी, तरुण तरुणी, एवं प्रकारेण परिवर्तनं भवति। अग्रे अस्ति दिगुसमासक्षेत्रे अपि गिप् प्रत्ययः भवति। यथा त्रिलोक त्रिलोकी, अष्टाध्याय अष्टाध्यायी। परीक्षां प्रश्नः भवितुम् अर्हति, अष्टानाम् अध्यायानां समाहारः अष्टाध्यायी, सप्तशत सप्तशती। अग्रे समानपतिः यस्या जा सपत्नी, एकपत्नी वीरपत्नी,
एवमपि परिवर्तनं भवति। वृक्षकपि वृक्षकपायि, अग्नि अग्नायि। अत्यंत महत्वपूर्ण अंशः अस्ति। यथा परीक्षायां बहुवारम् एतादृशः प्रश्नः आगच्छति, अग्नि स्त्रीलिङ्गरूपं किं? तत्र अग्नायि इति लेखितुम् अर्हामः। शिवस्य शिवानी भवति, अग्नि अग्नायि, शिव शिवानी एवं परिवर्तनं भवति। अग्रे पश्यामः। मनु मनायि, मनु इति शब्दस्य स्त्रीलिङ्गरूपं भवति मनायि। अग्रे नर्तक नर्तकी, अहं प्रारम्भिकसमये एव एतत् स्मारितवान्, नर्तकः नर्तकी स्त्रीलिङ्गे। तथैव गौर गौरी, मत्स्य मच्छी, मनुष्य मनुषी। किञ्चित् स्मरणे स्थातव्यम्, एतद् स्थापनीयं भवति। मनुष्यः परीक्षायां प्रश्नः आगच्छति, मनुष्य स्त्रीलिङ्गरूपं किं? मनुषी। तथैव खनकः खनकी, रजकः रजकी, हय हयि। अग्रे पश्यामः। केचन लघु लघु वाक्यानि भविष्यन्ति, एकपदेन कथं पूरणं भवति, प्रश्नः कथम् आगच्छन्ति तदपि पश्यामः। सूर्य सूरी, सूर्यस्य मानवस्त्री भवति कुन्ती, सूर्यस्य देवी स्त्री भवति छाया। एतद् कश्चन अत्यन्त परीक्षा उपयोगी प्रश्नः अस्ति, सर्वेषां कृते अस्ति। कदाचित् दशमश्रेणी छात्राणां कृते परीक्षायां भवितुम् अर्हति, द्वादशश्रेणी छात्राणां कृते अपि परीक्षायां भवितुम् अर्हति, अथवा पात्रता परीक्षायामपि ये सिद्धतां कुर्वन्ति तेषां प्रश्नपत्रे भवितुम् अर्हति। सूर्यस्य देवी स्त्री का? सूर्यस्य देवी स्त्री भवति छाया। अथवा सामान्यरूपेण यदि पृच्छति, सूर्य किं भवति? सूर्य सूरी। सूर्यस्य देवी स्त्री मानवी स्त्री भवति कुन्ती, सूर्यस्य देवी स्त्री छाया। तथैव सुन्दर सुन्दरी, तरुण तरुणी एवं प्रकारेण भवति। अग्रे अस्ति मातामह मातामही, पितामह पितामही। तथैव केचन इतोपि अत्यन्त उपयोगिनः सन्ति, यथा पटु पटुवी, पटुः अपि भवति। मृदु मृदुवी, तनु तनुवी, तनुः अपि भवति। लघु लघ्वी लघु एवं प्रकारेण परिवर्तनं भवति। इतोपि कुत्रचित् परिवर्तनं भवति, यथा बहु बह्वी, अहि अहि दीर्घैकार आगच्छति केवलं। कपि कपि, मुनि मुनि एवं प्रकारेण सामान्यरूपेण परिवर्तनं भवति। अग्रे अस्ति गणकस्य स्त्री गणकी, गणकस्य स्त्री गणकी। गोपस्य स्त्री गोपी, गोपजातीया स्त्री गोपा। अत्यंत उपयोगिनः अस्ति, परीक्षा उपयोगी वर्तते। गोपस्य स्त्री का इति पृच्छति चेत् तत्र गोपा इति लेखितुम् अर्हति। गोपस्य स्त्री गोपी, स्मरणे वयं स्थापयामः, गोपस्य स्त्री गोपी, किन्तु गोपजातीया स्त्री गोपा। एकपदीकरणे ये प्रश्नाः भवन्ति ते अत्यन्त महत्त्वपूर्णाः वर्तन्ते सर्वदा। ब्राह्मण ब्राह्मणी, वैश्या वैश्या वैश्यी, एकं भवति वैश्यी, अन्यम् एकमस्ति वैश्या। वैश्यजातीया स्त्री भवति वैश्या। तथैव शूद्र शूद्री शूद्रा, शूद्रजातीया स्त्री भवति शूद्रा। शूद्रस्य स्त्री शूद्री, किन्तु शूद्रजातीया स्त्री भवति शूद्रा। या शूद्रजातिमध्ये निवसति, या किं शूद्रजातिमध्ये निवसति सा भवति शूद्रा, किन्तु यः शूद्रस्य स्त्री भवति सा भवति शूद्री। तथैव पाणिगृहीत पाणिगृहीती, पुनश्च रक्षिता स्त्री भवति पाणिगृहीता। प्रश्नः भवति परीक्षासु कदाचित्, पाणिगृहीता इत्युक्ते का रक्षिता स्त्री, अथवा रक्षिता स्त्री इत्युक्ते किं भवति? एकपदीकरणं पाणिगृहीता। अग्रे पुनः पश्यामः। इन्द्र इन्द्राणी, इतोपि कश्चन अत्यन्तं महत्त्वपूर्णः भवति। इन्द्रस्य स्त्री का भवति? इन्द्रस्य स्त्री इन्द्राणी। तत्रापि भवति इन्द्रस्य देवी स्त्री का इत्यपि कदाचित् प्रश्नः आगच्छति। इन्द्रस्य देवी स्त्री इन्द्राणी, सची इत्यपि लेखितुम् अर्हामः। वरुण वरुणानि, भवः भवानी, सर्व सर्वाणि। एतत् सर्वं भवन्तः स्क्रीन्शाट् नेतुमपि अर्हन्ति, अथवा नोट्बुक् मध्ये अपि लेखितुम् अर्हन्ति। महत् हिमं किं भवति? हिमानि। तथैव महत् अरण्यम् अरण्यानि। एतत् किञ्चित् स्मरणे स्थापयन्तु। यवनानां लिपि यवनानि, दुष्टयवः यवानि, किन्तु यवनानां लिपि भवति यवनानि। तथैव स्वयं शिक्षयित्री उपाध्याया,
या स्वयं पाठयति सा भवति उपाध्याया, किन्तु उपाध्यायस्य स्त्री भवति या, अर्थात् उपाध्यायी इत्युक्ते शिक्षकः, शिक्षकस्य स्त्री भवति उपाध्यायी। तथैव मातुल शब्दस्य भी मातुला भवति, मातुलानी अपि भवति। या स्वयं व्याख्यां करोति सा भवति आचार्या, क्षम्यतां, स्वयं या व्याख्यां करोति सा भवति आचार्या, किन्तु आचार्यस्य स्त्री जास्ति आचार्यिणी भवति। तथैव क्षत्रिय क्षत्रियाणि, क्षत्रियजातीया स्त्री भवति क्षत्रिया, या क्षत्रियस्य स्त्री भवति सा भवति क्षत्रियी। एवं प्रकारेण केचन अत्यन्त महत्त्वपूर्ण अंश आसीत्। तथैव चन्द्रमुख चन्द्रमुखी, सुकेश सुकेशी, अतिकेश अतिकेशी, कुत्रचित् वारद्वयं भवति चन्द्रमुखी चन्द्रमुखा, सुकेशी सुकेशा, अतिकेशी अतिकेशा। अग्रे पश्यामः। केषुचित् स्थानेषु एतस्यापि परिवर्तनं भवति। उन्नतनासिक उन्नतनासिका अथवा उन्नतनासिकी उभयं भवति। कृशोदरी कृशोदरा, कृशोदरा कृशोदरी अथवा कृशोदरा, व्योष्ट व्योष्टि व्योष्टा। एवं प्रकारेण बहुषु स्थानेषु सामान्य परिवर्तनम् अपि भवति। युवन् युवती। हाँ, कश्चन अत्यन्त महत्त्वपूर्ण अस्ति। अकृत्रिमा भूमि स्थली, कृत्रिमा भूमि स्थला। एतदपि भवन्तः स्क्रीन्शाट् नेतुम् अर्हन्ति। पाठयत् पाठयन्ति, शत्रुप्रत्ययन्तस्थाने पाठयत् पाठयन्ति, पठत् पठन्ति, पिपठिषत् पिपठिष्यन्ति। एवं प्रकारेण केषुचित् स्थानेषु परिवर्तनमपि भवन्ति। प्रायतः शत्रुप्रत्ययान्ते स्त्रीलिङ्गे दीर्घैकार आगच्छति, तप्रत्ययान्ते आकार आगच्छति। किं किं ज्ञातवन्तः? टाप् प्रत्यय इत्युक्ते भवति आकार आगच्छति, यस्य शब्दस्य अन्ते अ भवति तदनन्तरं सर्वदा आ भवति। तथैव अ इति वर्णं त्यक्त्वा अन्ये ये वर्णाः सन्ति ते हर्षैकार भवतु, दीर्घैकार भवतु, अथवा हलन्तवर्ण भवतु, अथवा हर्षौ भवतु, दीर्घौ भवतु, सर्वत्र दीर्घैकार एव आगच्छति। दीर्घैकार तु नास्ति एव, अतः सर्वेषु स्थानेषु दीर्घैकार एव परिवर्तने भवति। अकारस्थाने आकार भवति प्रायतः, अन्येषु यत् हर्षै हलन्त हर्षौ अथवा दीर्घौ स्थाने एतदेव आगच्छति, दीर्घैकार एव भवति। क्षम्यताम्, अत्र दीर्घैकार एव भवति। अग्रे पश्यामः। इदानीं किं किं ज्ञातवन्तः? स्त्रीप्रत्यय इत्युक्ते किं ज्ञातवन्तः? स्त्रीप्रत्ययस्य परिभाषा ज्ञातवन्तः। टाप् प्रत्यय गिप् प्रत्यय विषये अपि ज्ञातवन्तः। इदानीं परीक्षोपयोगिनः ये प्रश्नाः सन्ति तेषाम् उपरि अपि इदानीं चर्चां वयं कुर्मः। प्रथमः प्रश्नः अस्ति, यवनानां लिपि का? अमुक्तवान् तदा एव यवनानां विषये। दुष्टयवः किम् अस्ति? यवनानां लिपि किम् अस्ति? अतः ये उत्तरं जानन्ति ते कामेण्ट् बाक्स् मध्ये अपि उत्तरं लेखितुम् अर्हन्ति। यवनानां लिपि का? अत्र समीचीनम् उत्तरं भवति यवनानि इति। दीर्घैकार एव अस्ति। दुष्टयवः यवानि, किन्तु यवनानां लिपि यवनानि। अग्रे अस्ति, इन्द्रस्य स्त्री का? इन्द्रस्य स्त्री का? क्षम्यताम्, इन्द्र इति न, शूद्र भवति। शूद्रस्य स्त्री का? शूद्रा, शूद्री, शूद्रा, शूद्रप्रिया। एवं प्रकारेण चत्वारः विकल्पाः सन्ति। शूद्रस्य स्त्री का इति। अत्र समीचीनम् उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। अत्र शूद्रस्य स्त्री भवति शूद्री इति भवति। शूद्रस्य स्त्री शूद्री। तथा शूद्रस्य अपि प्रश्न तत्र भिन्नरूपेण द्वयम् आगच्छति। यथा शूद्रजातीया स्त्री भवति शूद्र, ये शूद्रजातीया भवन्ति तेषां कृते भवति शूद्रा, किन्तु ये शूद्रस्य स्त्री भवति सा भवति शूद्री। अग्रे अस्ति, प्रियतर शब्दस्य स्त्रीलिङ्गे किं भवति? यत् प्रियतर इति शब्दः अस्ति तस्य स्त्रीलिङ्गे किं भवति? अत्र प्रियतर इति स्थाने रकारस्य हलन्त इति नष्टं जातं। प्रियतर इति शब्दस्य स्त्रीलिङ्गे किं भवति? प्रियतर इति शब्दे स्त्रीलिङ्गे किं भवति? क्षम्यतां, हलन्त अत्र नास्ति एव। प्रियतर, प्रियतरा। तथैव अग्रे, पश्यत् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? पश्यत् इति शब्दः भवति शत्रुप्रत्ययान्तशब्दः। शत्रुप्रत्यये दृश् धातुः शत्रुप्रत्ययोगे पश्यति इति रूपं भवति। तस्य स्त्रीलिङ्गरूपं किम् अस्ति? पश्यन्ति, पश्यति, पश्यन्ति, पश्यति।
चत्वारः विकल्पाः सन्ति। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। किं भवति पश्यत् इति शब्दस्य स्त्रीलिङ्गरूपं? पश्यत् इति शब्दस्य स्त्रीलिङ्गं भवति पश्यन्ति, दीर्घैकार एव आगच्छति। अग्रिमः प्रश्नः अस्ति अग्नेः पत्नी का? अग्नेः पत्नी का? अग्नेः पत्नी अग्नायी, शुद्धम् उत्तरं भवति। बहुवारमपि परीक्षासु अयं प्रश्नः आगच्छति। चतुर्थशब्दस्य स्त्रीलिङ्गे रूपे किं भवति? चतुर्थः शब्दः अस्ति पूर्णवाचकशब्दः, तस्य स्त्रीलिङ्गरूपं किं भवति? यथा एक, एका, प्रथम, क्षम्यताम्, एक तु संख्यावाचके गच्छति। पूर्णवाचकसंख्या भवति प्रथमा, द्वितीया, तृतीया। पूर्णवाचके प्रथम, प्रथमा, स्त्रीलिङ्गे द्वितीय, द्वितीया, तृतीय, तृतीया, तथैव चतुर्थ, चतुर्थी इति भवति। चतुर्थ, चतुर्थी इति भवति। अग्रे अस्ति कृत्रिमा भूमि इत्युक्ते का? भूमिसन्दर्भे एव उक्तवान्, कृत्रिमा भूमि भवति स्थला। अग्रिमा अस्ति अकृत्रिमा भूमि स्थली, कृत्रिमा भूमि स्थला। सूर्यस्य मानवी स्त्री का? सूर्यस्य मानवी स्त्री का? सूर्यस्य स्त्री भवति सूर्या, तथैव सूर्यस्य मानवी स्त्री भवति सूरी, दीर्घैकार एव आगच्छति। अतः अत्र समीचीनम् उत्तरं भवति सूरी इति। अग्रे अस्ति वैश्यजातीया स्त्री का? वैश्यजातीया स्त्री का? अत्रापि द्वयमस्ति, वैश्यजातीया स्त्री का, वैश्यस्य स्त्री का। वैश्यस्य स्त्री भवति, वैश्यस्य जातीया स्त्री भवति वैश्या। यतो एते अत्यन्त सरलाः प्रश्नाः, अतः एतेषु विषयेषु अधिकम् अहं चर्चां न कृत्वा एव गच्छामि। प्रयुक्त्वा भृत्या का? प्रयुक्ता भृत्या का? पतिमती, पतिपत्नी, पुनश्च अस्ति पतिमती, पतिवनी। कश्चन अत्यन्त कष्टः प्रश्नः अस्ति, अस्य सरलम् उत्तरं भवति पतिमती इति। कर्तृशब्दस्य स्त्रीलिङ्गे किं भवति? कर्तृशब्दस्य स्त्रीलिङ्गे रूपे किं भवति? कर्ता, कर्त्री, पुनश्च अस्ति कर्त्री, अग्रे अस्ति कर्त्री इति। अतः एतस्य समुचितं विकल्पं किं भवति? कर्तृशब्दस्य स्त्रीलिङ्गे किं भवति? कर्तृशब्दस्य स्त्रीलिङ्गरूपं कर्त्री इति आगच्छति। अग्रे अस्ति विवाहिता स्त्री का? विवाहिता स्त्री का? अत्रापि चत्वारः विकल्पाः सन्ति। विवाहिता स्त्री का? पाणिगृहीति, पाणिगृहीति दीर्घैकार अस्ति, पाणिगृहीता अथवा पाणिगृहीता। एतादृशाः प्रश्नाः यदा आगच्छन्ति तदा किञ्चित् अस्माकं हर्षैकार दीर्घैकार मध्ये किञ्चित् ध्यानं दातव्यं भवति, अन्यथा बहु समस्या भवति। यतः कुत्र हर्षैकार अस्ति, पुनश्च कुत्र दीर्घैकार भवति, एतयोः मध्ये किञ्चित् अधिकम् अस्माकं ध्यानं दातव्यम्। अतः प्रश्नः अस्ति पाणिगृहीता अर्थात् विवाहिता स्त्री का इति प्रश्नः अस्ति। विवाहिता स्त्री भवति पाणिगृहीति इति। विवाहिता स्त्री पाणिगृहीति। रक्षिता स्त्री पाणिगृहीता। यदि रक्षिता स्त्री पृच्छति तर्हि तत्र पाणिगृहीता, किन्तु विवाहिता स्त्री पाणिगृहीति। गच्छति या सा, सा का? या गच्छति सा का? गच्छति या सा गच्छन्ति इति। अर्थात् स्त्रीलिङ्गे गच्छति अत्र अर्थं भवति गम धातुः, अत्र गच्छन् शब्दस्य स्त्रीलिङ्गे रूपे भवति गच्छति या सा गच्छन्ति। उपकारिन् शब्दस्य स्त्रीलिङ्गरूपं किम् अस्ति? उपकारिन् सरलमस्ति। उपकारिन् शब्दस्य स्त्रीलिङ्गरूपं किम्? चत्वारः विकल्पाः सन्ति। उपकारिणी, उपकारी, उपकारिणी, उपकारिणी। यत्र हर्षै दीर्घै मध्ये कन्फ्यूस् कुत्रचित् करोति चेत् तत्र हर्षै दीर्घै मध्ये किञ्चित् ध्यानं दातव्यम्। उपकारिन्, उपकारिणी इति भवति। अग्रिमः प्रश्नः अस्ति दर्शयत् शब्दस्य स्त्रीलिङ्गे रूपे किं भवति? दर्शयत् शब्दस्य स्त्रीलिङ्गरूपं किं भवति? दर्शयत्, दर्शयन्ति, शत्रुप्रत्ययान्त एव वर्तते। अग्रे अस्ति बृहत् शब्दस्य स्त्रीलिङ्ग स्थवत्, किन्तु अत्र स्त्री भवति, त आगच्छति। बृहत् शब्दस्य स्त्रीलिङ्गरूपं किं भवति? बृहत्, बृहत्, बृहति, बृहत्, बृहति एवं प्रकारेण भवति। चतुर्थविकल्पः एव अत्र समीचीनं भवति। चतुर्थ इति न, चतुर्थ प्रथमद्वयं शुद्धम् अत्र भवति। अग्रिमः अस्ति
निर्भीक शब्दस्य स्त्रीलिंगे किं भवति? निर्भीक शब्दस्य स्त्रीलिंगे किं भवति? निर्भीक निर्भीका इति भवति। अत्यंत सरलः प्रश्नाः सन्ति। श्वशुरः शब्दस्य स्त्रीलिंगे रूपे किं भवति? श्वशुरः शब्दस्य स्त्रीलिंगे रूपे किं भवति? चत्वारः विकल्पाः सन्ति। श्वशुः, श्वसः, श्वशुः, श्वशुः इति एवं प्रकारेण चत्वारः विकल्पाः सन्ति। अत्र समुचितविकल्पः भवति श्वशुः इति भवति, श्वशुरशब्दस्य स्त्रीलिंगे रूपे। अग्रे अस्ति अष्टानाम् अध्यायानां समाहारः किं भवति? अष्टाधात्री, अष्टाध्यायी, अष्टाध्यायी, अष्टाध्याय्या। अत्र समीचीनं विकल्पं भवति अष्टाध्यायी। यतोहि द्विगुसमासक्षेत्रे प्रायः सर्वदा स्त्रीलिङ्गे एव भवति। दशरथस्य कति पत्न्यः आसन्? स्त्रीलिङ्गसन्दर्भात् एव अस्ति। अयं प्रश्नः 2016 तम वर्षे OSCT परीक्षायाम् एव आसीत्। दशरथस्य कति पत्न्यः आसन्? अत्र स्त्रीलिङ्गज्ञानं स पृच्छति। यथा अस्ति एकः, एका, एकं, तथैव द्वे, द्वे, द्वे। द्वि इति शब्दे प्रायः सर्वत्र समानः भवति, पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे। तथैव त्रय, त्रीणि, क्षम्यतां, त्रयः, तिस्रः, त्रीणि, चत्वारः, चतस्रः, चत्वारि। एवं प्रकारेण संख्यानां क्षेत्रे परिवर्तनं भवति। अतः दशरथस्य तिस्रः पत्न्यः आसन् इति समीचीनम् उत्तरं भवति। अग्रे अस्ति इदं शब्दस्य नपुंसकलिङ्गे द्वितीय बहुवचने किं भवति? इदं नपुंसकलिङ्गे अस्ति। एतत् शब्द इति सन्दर्भात् एव अयं प्रश्नः अस्ति। इदम्, इमानि इति शुद्धम् उत्तरं भवति। अत्र इदम्, इमानि इति शुद्धं भवति। इदम्, इमे, इमानि, इदम्, इमे, इमानि एवं प्रकारेण भवति। पाचकशब्दस्य स्त्रीलिङ्गरूपं किं भवति? पाचक, पाचिका, क्षम्यतां, पाचक, पाचिका इति शुद्धम् उत्तरं भवति। एवं प्रकारेण केचन प्रश्नाः अत्यन्तं परीक्षोपयोगिनः आसन्, येषां विषये वयं चर्चां कृतवन्तः। इतोपि महत्त्वपूर्णाः प्रश्नाः सन्ति। इतोपि केचन प्रश्नाः आसन् ये बहुवारं परीक्षासु अपि आसन्। अतः एतेषां सर्वेषां प्रश्नानाम् उपरि इदानीम् अस्माकम् अत्र चर्चा जाता। आशा करोमि भवन्तः सर्वे अपि स्त्रीप्रत्ययविषये ज्ञातवन्तः। यदि कुत्रचित् भवतः संशयः अस्ति चेत् भवन्तः कामेण्ट् बाक्स् मध्ये अपि मां प्रष्टुम् अर्हन्ति। तावत्पर्यन्तं विरमामि। जयतु संस्कृतं, वदतु संस्कृतं। धन्यवादः, नमस्कारः।